वेदस्य तत्त्वमखिलं विनिवेदयन्तम् वेदान्तसारनिकरं प्रतिपादयन्तम् वेदस्य तत्त्वमखिलं विनिवेदयन्तम् वेदान्तसारनिकरं प्रतिपादयन्तम् काञ्चीस्थशङ्करमठं परिमण्डयन्तम् काञ्चीस्थशङ्करमठं परिमण्डयन्तम् श्रीचन्द्रशेखर गुरुं प्रणमामि सन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम्। ऐक्यं विधातुमिह भारतमाश्रयन्तम् मैत्री प्रचारमनसा परिकल्पयन्तम् ऐक्यं विधातुमिह भारतमाश्रयन्तम्।